येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। अद्यतनवर्गस्य आरम्भं कुर्मः। कारकाधिकारे अनभिहिते इति सूत्रम् अस्माभिः दृष्टं। तदनन्तरं कर्मणि द्वितीया इति द्वितीया विभक्तिविधायकसूत्रस्य विवरणं चलति। तत्र द्वितीया विभक्ति इति वयं जानीमः। तत्र त्रिधा द्वितीया विभक्तिः विधीयते इत्यपि अस्माभिः दृष्टं ह्यः। तत्र किं किम् अस्ति इति दर्शयामि। तत्र एतदस्ति। एवं तत्र तस्य विवरणमस्ति। द्वितीया विभक्ति त्रिधा भवति। कारकद्वितीया, उपपदद्वितीया, अनन्तरं कर्मप्रवचनीयद्वितीया इति। केवलं पुनस्मरणाय वदामि। कर्मसंज्ञां पुरस्कृत्य प्रवर्तमाना द्वितीया कारकद्वितीया, परिगणितपदानां योगमात्रेण प्रवर्तमाना द्वितीया उपपदद्वितीया, इत्युक्ते अभितः परितः इत्यादि इत्यादि वयम् अग्रे पठामः। कर्मप्रवचनीय संज्ञां पुरस्कृत्य प्रवर्तमाना द्वितीया कर्मप्रवचनीय द्वितीया, तदपि वयम् अग्रे तत्र आरम्भः। कर्मणि द्वितीया इत्यत्र किमस्ति? अनुक्ते कर्मणि द्वितीया स्यात्। तद्वयं ह्यः दृष्टवन्तः। अनुक्ते इत्युक्ते अनभिहिते, अनभिहिते कर्मणि अथवा अनिर्दिष्टे कर्मणि, तस्य विस्तृतं विवरणं वयं ह्यः दृष्टवन्तः गतवर्गे। द्वितीया विभक्ति विधायकं सूत्रमिदं। कर्मणि द्वितीया भवति इति अनेन सूत्रेण उच्यते। किं तर्हि कर्म इति वयं जानीमः इत्याकाङ्क्षायां। तत्र कर्मसंज्ञा विधायकानि 8 सूत्राणि सन्ति अग्रे। एतत् तत्र कर्तुरीप्सिततमं कर्म इति प्रथमं सूत्रं। तदनन्तरम् इतोपि 7 सूत्राणि कर्मसंज्ञा विधायकानि सूत्राणि भवन्ति। तेन सह कानिचन वार्तिकानि अपि सन्ति, कर्मसंज्ञा विधीयते। एवं तत्र 8 सूत्रैः कैश्चित् वार्तिकैश्च कर्मसंज्ञा विधीयते। एतैः सूत्रैः इदं कर्मेति निर्णये जाते प्रकृतसूत्रेणैव द्वितीया प्रवर्तनीया। अर्थात् कारक द्वितीया इति कर्मकारक विधायक सूत्राणि अनेकानि भवन्ति, परन्तु तस्मिन् यदा कारके तत्र कर्मसंज्ञा विधायकं सूत्रं द्वितीया विभक्ति विधायकं सूत्रम् एकमेव, तत् कर्मणि द्वितीया इति प्रकृतसूत्रेणैव द्वितीया भवति। 8 सूत्रैः कर्मसंज्ञा विधीयते, परन्तु द्वितीया विभक्ति विधायकं सूत्रं तु एकमेव अस्ति, तत्र कर्मणि द्वितीया इति। तदेव अतः कर्मसंज्ञा विधायकानि सूत्राणि बहूनि, कर्मसंज्ञाम् अवलम्ब्य द्वितीया विभक्ति विधायकं सूत्रम् एकमेव अस्ति, एकमेव सूत्रमस्ति। उपपदद्वितीय विधायकानि सूत्राणि वार्तिकानि च अन्यानि सन्ति, तद् वयम् अग्रे वयं पश्यामः। तत्र कानिचन सूत्राणि तत्र तादृशानि सन्ति, वार्तिकानि अपि सन्ति। अतः येन येन सूत्रेण कर्मसंज्ञा विधीयते तत्र तत्र कर्मणि द्वितीयेति एकेनैव सूत्रेण द्वितीया प्रवर्तते इति तस्य सारांशः, इति तस्य आशयः। अर्थात् द्वितीया विभक्ति विधायकं सूत्रम् एकमेव अस्ति,
कर्मकारकविधायकानि सूत्राणि अनेकानि सन्ति इति अस्ति। उपपदविभक्ति विषयः भिन्नः, तत्र सः विषयः भिन्नः अस्ति। अग्रे गच्छामः। सर्वासु कारकविभक्तिषु एषैव सरणिः आहता पाणिनिना इति स्मरणीयम्। इति सर्वत्र एवं भवति। यदा सम्प्रदानम् इति कारकं भवति अथवा अधिकरणम् इति कारकं भवति, कारकविधायकानि सूत्राणि अनेकानि भवन्ति, परन्तु सप्तमी अधिकरणे च इति सूत्रम् एकमेव भवति। तत् सप्तमी विभक्तिविधायकं सूत्रं, सम्प्रदाने चतुर्थी इति विभक्तिविधायकं सूत्रम् एकमेव भवति। अपादाने पञ्चमी इति पंचमी विभक्ति विधायकं सूत्रम् एकमेव भवति। इति एषा सरणी पाणिनिना सर्वत्र आहता इति स्मरणीयम् इति उक्तम्। सर आहता इति सूत्रस्य रूपं किमस्ति सर? आहता इति तप्रत्ययान्त स्वीकृता इत्यर्थः। मूल धातु का अस्ति तत्र? हृ धातु, आ इति उपसर्गः। इसका मतलब लेना ऐसे होता है क्या? स्वीकृता, स्वीकृता इति अर्थः। स्वीकृता। आहरति, आहता इति, आहृता इति, आहता इति हृ धातु नास्ति तत्र। कारकद्वितीया इति अस्ति, कारकद्वितीया इति अस्ति। तत्र पुनः किमस्ति, पाचकः तण्डुलान् पचति इति वस्तुतः ह्यस्तनविषयः। अहं तत् केवलम् एकवारं स्मारणाय तदग्रे गन्तुम् एतत् पुनः वदन्नस्मि। पाचकः तण्डुलान् पचति इति अस्ति। तत्र कर्तुः इप्सितमं कर्म इति कर्तुः क्रियया आप्तुम् इष्टतमं कारकं कर्म सप्तम्यं स्यात्। पाचकः तण्डुलान् पचति इत्यत्र पाचकः कर्ता, तस्य पाकक्रियया आप्तुम् इष्टतमः तण्डुलः कर्म, अतः कर्मभूता तण्डुलात् कर्मणि द्वितीयेति द्वितीया विभक्ति भवति इति समन्वयः एतस्य। एतावत् अस्माकं विषयः जातः। इदानीम् अस्माभिः एतावत्पर्यन्तं वयं ह्यः दृष्टवन्तः। इदानीम् अस्माकं पुनः वयं टेक्स्ट् मध्ये गच्छामः। यदा अस्माकं तत्र एवमस्ति, अभीत अनभिहित इति तत्र विषयद्वयं तत्र उक्तम् अस्माभिः। तत्र अनभिहिते कारके येन केनापि शब्देन यदि कारकम् अभिहितं नास्ति तर्हि तत्र द्वितीया विभक्तिः भवति इति तत्र उक्तम्। तर्हि अभिहितं भवति चेत् किं भवति इति प्रश्नः अस्ति। अर्थात् अनभिहिते तु द्वितीया विभक्ति भवति इति पश्यतु। अनुक्ते कर्मणि द्वितीया स्यात् इत्युक्ते अनभिहिते कर्मणि द्वितीया स्यात्। केन अभिहिते अनभिहिते इति तत्र वयं पश्यामः। तत् वयं जानीमः च। यदा प्राये तत्र तिङ् प्रत्ययेण अभिहिते इति वयं पूर्वं दृष्टवन्तः। सूदेन तण्डुलः पच्यते इत्यत्र पच्यते इति क्रियापदेन तिङ् प्रत्ययेन तत्र कर्म अभिहितमस्ति इति वयं दृष्टवन्तः। एतस्य उदाहरणं हरिं भजति इति, तस्यापि विवरणं मया ह्यः कृतम्। इदानीं विषयः एवमस्ति, अभिहिते किं भवति? यदि कर्म अभिहितं भवति, कर्मणि अनभिहिते कर्मणि द्वितीया स्यात्। अभिहिते तु तत्र किं भवति इत्युक्ते, अभिहिते तु कर्मणि प्रातिपदिकार्थमात्रे इति प्रथमा एव इति विषयः। तत्र यदा अभिहितं भवति तत्र प्रथमा विभक्ति भवति। कर्म अभिहितमस्ति, पुनः किं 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 दर्शनीयमस्ति? पुनः प्रातिपदिकार्थः दर्शनीयः। प्रातिपदिकार्थः दर्शनीयः, बोधनीयः। तदर्थं तत्र प्रथमा विभक्ति अस्ति। तत्र एकं वार्तिकमपि अस्ति महाभाष्ये, अभिहिते प्रथमा इति तत्र वार्तिकमस्ति। अभिहिते प्रथमा इति तत्र वार्तिकमस्ति। तत्र पश्यतु, यत्र अभिहितं भवति तत्र कर्म अभिहितं भवति, तत्र तु प्रातिपदिकार्थमात्रे इति प्रथमा एव भवति। तस्मिन् विषये वयं यदा ह्यः दृष्टवन्तः, सूदेन तण्डुलः पच्यते इति वाक्यं वयं दृष्टवन्तः। तत्र पच्यते इति ते इति प्रत्ययः, तेन प्रत्ययेन क्रियापदेन तत्र कर्म अभिहितमस्ति।
तर्हि कर्म बोधितमस्ति चेत् पुनः तत्र प्रातिपदिकस्य सद्भावः अस्ति, प्रातिपदिकस्य सद्भावः भवति। तर्हि प्रातिपदिकार्थं दर्शयितुं पुनः प्रथमा विभक्ति भवति। तदेव अभिहिते। अभिहिते इत्युक्ते कर्मणि अभिहिते, कर्मणि अभिहिते तत्र किं भवति, प्रथमा विभक्ति भवति। तस्मादेव कर्मणि प्रयोगे वयं तत्र कर्म यद् भवति तत् प्रथमा विभक्तौ वयं तस्य प्रयोगं कुर्मः इति वयं जानीमः। यदा वयं बाल्यकाले विद्यालयेषु वयं पठामः न, कर्तरिप्रयोगे कर्ता प्रथमा, कर्म द्वितीया, अनन्तरं क्रियापदम् एवं परस्मैपदम् अथवा आत्मनेपदम् इत्यादिकं। तत् किमर्थं कर्ता प्रथमा इति न, तत्र कर्तृर्थे यः प्रातिपदिकम् अस्ति, यत् प्रातिपदिकम् अस्ति तस्य प्रथमा विभक्तौ प्रयोगः भवति। प्रातिपदिकार्थमात्रे प्रथमा इति, कर्तर्थे प्रथमा नास्ति। कर्तर्थे तु कर्तार्थः तु क्रियापदस्य तिङ् प्रत्ययेन बोधितः, परन्तु बाल्यकाले यदा वयं तदेव पठयामः, यदा कर्मणि प्रयोगे कर्ता तृतीया विभक्तौ भवति, कर्म प्रथमा विभक्तौ भवति। कर्म कदापि प्रथमा विभक्तौ न भवति, कर्म तु द्वितीया विभक्तौ एव भवति, कर्मणि द्वितीया। परन्तु स्कूल्स् लेवल् मध्ये वयं तदेव सरलतया पाठयितुं बोधयितुं तावत् लेवल् मध्ये तत् सम्यक् अस्ति, परन्तु हायर् लेवल् मध्ये तत् सम्यक् नास्ति। तत्र कर्म बोधयितुं प्रथमा कदापि न भवति, कर्तृबोधकनाय प्रथमा न भवति कुत्रापि। तत् केवलं प्रातिपदिकार्थम् एव बोधयति, तत्र न कर्तारं बोधयति न कर्म बोधयति इति स्पष्टता करणीया मनसि तस्मिन् विषये। तर्हि तावदस्ति। तदनन्तरम् इदानीं पश्यामः, इदानीम् अभिहिते तु प्रातिपदिकार्थमात्रे प्रथमा इति उक्तम्। इदानीं कर्तुः, इदानीं कर्मणः अभिधानम् अनभिधानम् इति विषयद्वयम् आहतम्, अथवा अभिहितम् अनभिहितम् इति अस्ति, अथवा उक्ते अनुक्ते इति अभवत्। इदानीं केन केन प्रत्ययेन अथवा केन केन प्रयोगेण, तत्र शब्दानां प्रयोगेण अभिहितं भवति कर्म इति प्रश्नः। अर्थात् अभिहितं केन, अनभिहिते इति उक्तं, तर्हि प्रश्नः भवति अभिहिते तु कथं, तस्य उत्तरम् उक्तं प्रथमा। तर्हि अभिधानं केन केन भवति, अभिधानं केन केन प्रत्ययेन कर्मणः अभिधानं भवति, अथवा केन केन प्रयोगेण कर्मणः अभिधानं भवति। बुद्ध्या एव वदामि, कारणं समासः अपि विषयः, तत्र प्रत्ययः नास्ति, समासः इत्यत्र प्रत्ययः नास्ति, सः प्रयोगः। तर्हि कुत्रचित् प्रयोगेण कुत्रचित् प्रत्ययेन, तत्र वृत्त्या, यदा कुत्रचित् प्रयोगः नाम वृत्ति, यदा समासवृत्त्या अपि भवति, कुत्रचित् निपातेन अपि कर्म अभिहितं भवति। तर्हि तत्र तत्र किं भवति, प्रातिपदिकार्थ लिङ्गपरिमाणवचनमात्रे प्रथमा इति तु भवति। अभिहिते तु कर्मणि प्रातिपदिकार्थ मात्रे इति प्रथमा एव भवति। तत्र तस्मिन् विषये एव इदानीम् अग्रे पश्यतु। अभिधानं च प्रायेण तिङ् कृत् तद्धित समासैः इति उक्तं। तत्र अभिधानं केन केन भवितुम् अर्हति, अर्थात् केन केन अभिहितं भवति इत्यस्य उत्तरमस्ति तत्र किं, प्रायेण तिङ् कृत् तद्धित समासैः इति अस्ति। तत्र एतदस्ति समासैः इत्यनन्तरं विवक्षितमिति, अर्थात् अभिधानं च तत्र विवक्षितम् इति। अर्थात् कथम्, एतद् मनोरमां पश्यतु, अत्र समासैः कृत्तद्धित समासैः विवक्षितम् इति, तावत् तत्र विभक्तिकम् अस्ति। तत्र किं किम् अस्ति इति वयं पश्यामः। तत्र केन केन तत्र एतद् भवितुमर्हति। तिङ् प्रत्ययेन कर्मणः अभिधानं भवितुमर्हति, कृत् प्रत्ययेन कर्मणः अभिधानं भवितुमर्हति, तद्धित प्रत्ययेन कर्मणः अभिधानं भवितुमर्हति, समासेन कर्मणः अभिधानं भवितुमर्हति। एवं चत्वारः प्रकारः अत्र उक्तः। एतद्विहाय कुत्रचित् निपातेन अपि कर्मणः अभिधानं भवितुम् अर्हति। तर्हि तत्र सर्वत्र यदि तादृश, यत्र तिङ् प्रत्ययेन कर्मणः अभिधानं भवति, कृत् प्रत्ययेन भवति, तद्धित प्रत्ययेन भवति, समासेन भवति,
तत्र तत्र पुनः कर्मबोधनाय पुनः तत्र द्वितीया विभक्ति न भवति इति आशयः। तत्र तु केवलं प्रथमा विभक्तिरेव भवति इति तस्य कथनस्य आशयः। इदानीं वयम् एकैकम् उदाहरणं पश्यामः। तत्र तिङ् प्रत्ययेन कथं कर्मणः अभिधानं भवति इत्यत्र तत्र पश्यतु। तत्र एकम् उदाहरणं वयं पश्यामः। तत्र वयं पश्यामः, तत्र किम् उदाहरणं दत्तमस्ति पुस्तके? हरिः सेव्यते इति उदाहरणमस्ति खलु। हरिः सेव्यते इति एतद् उदाहरणं तिङ् प्रत्ययेन। तत्र तस्य तमेव उदाहरणं वयं पश्यामः। तत्र हरिः सेव्यते इति अस्ति। इति तत्र अत्र प्रयोगः अस्ति सेव्यते, हरिः सेव्यते इति अस्ति। कर्ता नास्ति अत्र, वयं कर्तारमपि योजयामः। तत्र किं कुर्मः? एकं शब्दं कुर्मः। लक्ष्म्या हरिः सेवितः इति वयं स्वीकृतवन्तः। अत्र लक्ष्म्या हरिः सेव्यते इति अस्ति। लक्ष्म्या हरिः सेव्यते इत्यत्र पश्यतु। अत्र सेव्यते इति कर्मणि प्रयोगः, सेव्यते इति कर्मणि प्रयोगः भवति। तस्मात् अस्मिन् वाक्ये किं किम् अस्ति? एषः प्रयोगः, एतत् कर्ता भवति लक्ष्मी। तत्र एतेन सह एतेन किं भवति? सेव्यते इति प्रयोगः कीदृशः प्रयोगः? कर्मणि प्रयोगः। कर्मणि प्रयोगः इति कर्मणि प्रयोगः इत्युक्ते तत्र कर्म सेव्यते इति ते इति प्रत्ययेन कर्म अभिहितमस्ति। अत्र कर्मणि प्रयोगः इति कृत्वा तत्र किं भवति? अस्मिन् वाक्ये कर्म अभिहितम् अस्ति, कर्म अभिहितमस्ति। तस्मात् किं भवति? अत्र पुनः कर्मबोधक कर्मकारकं तु सेव्यते इत्यनेन ते इति प्रत्ययेन तत्र कर्मकारकं तु तत्र उक्तमस्ति। कर्मकारकम् उक्तम् इति कृत्वा तत्र किं भवति? पुनः हरिः इति वस्तुतः कर्म अस्ति, परन्तु हरिः इत्यस्य तत्र पुनः किमस्ति? कर्म अभिहितमस्ति। कर्म अभिहितमस्ति इति कृत्वा तत्र किं भवति? प्रातिपदिकार्थलिङ्गपरिमाणवचनमात्रे प्रथमा इति अत्र प्रथमा विभक्ति भवति। अत्र प्रथमा विभक्ति भवति। तर्हि पश्यतु, एवं भवति। एवं कर्ता अस्मिन् वाक्ये कर्म सेव्यते इत्यत्र कर्म अभिहितमस्ति, कर्म अभिहितमस्ति। तर्हि तिङ् प्रत्ययेन अभिहितमस्ति। अत्र तिङ् प्रत्ययेन अभिहितमस्ति इत्यस्य उदाहरणम् एतत्। एतादृश सर्वकर्मणि प्रयोगः एतस्य उदाहरणं भवति। तत्र सर्वत्र तिङ् प्रत्ययेन अभिहितं भवति। सर्वेषु कर्मणि प्रयोगेषु तिङ् प्रत्ययेन कर्मणः अभिधानं भवति इति। सूदेन तण्डुलः पच्यते इति वयं पूर्वं दृष्टवन्तः। सूदेन तण्डुलः पच्यते इति उदाहरणेपि एवमेव अस्ति। पच्यते इति कर्मणि प्रयोगः, तत्र ते इत्यनेन तत्र कर्म अभिहितमस्ति। तस्मात् प्रातिपदिकार्थस्य सद्भावात् तत्र तण्डुलशब्दात् प्रातिपदिकार्थलिङ्गपरिमाणवचनमात्रे प्रथमा इति प्रथमा विभक्ति भवति। अत्रापि एवमेवं भवति। लक्ष्म्या हरिः सेव्यते, कर्ता अस्ति लक्ष्मी, लक्ष्म्या इति तृतीया, तत्र तृतीया विभक्ति भवति। कर्तृकरणयोः तृतीया। सेव्यते इति कर्मणि प्रयोगः। तेन कारणेन तत्रापि किं भवति? सेव्यते इति तिङ् प्रत्ययेन कर्मणः अभिधानमस्ति इति कृत्वा पुनः प्रातिपदिकार्थलिङ्गपरिमाणवचनमात्रे प्रथमा इति हरिशब्दात् प्रथमा भवति। तस्मादेव कर्मणि प्रयोगे तत्र कर्मणः द्वितीया प्रथमा इति वयं वदामः। तत्र लक्ष्म्या हरिः सेव्यते इत्यत्र। रैट्। इदानीं वयम् अग्रे गच्छामः। तर्हि एतद् एकम् उदाहरणं तिङ् प्रत्ययेन कथं कर्मणः अभिधानं भवति इत्यस्य एतद् एकम् उदाहरणम्। एतानि सर्व कर्मणि प्रयोगाः अपि एतस्य उदाहरणानि भवन्ति। तत्र तु भवन्तः यं कमपि वाक्यं स्वीकरोतु, तर्हि तत्सर्वं तिङ् प्रत्ययस्य उदाहरणानि भवन्ति इति तद् एकमस्ति। तदनन्तरं पुनः वयम् अग्रे गच्छामः। द्वितीयः विषयः अस्ति तत्र अभिधानस्य। द्वितीयं
द्वितीयः विषयः तत्र किमस्ति, कृत् इति उक्तं। कृत् प्रत्ययेनापि कर्मणः अभिधानं भवति। कृत् प्रत्ययेन कर्मणः अभिधानं भवति इति कथमस्ति इति चेत् तस्मिन् विषये वयं पश्यामः। भवन्तः जानन्ति, एकं सूत्रमस्ति, भवतां केचन कदाचित् कृत् प्रकरणं पठितवन्तः स्युः। तर्हि तत्र एकं सूत्रमस्ति, तयोरेव कृत्यक्तखलर्थाः इति एकं सूत्रमस्ति। सर्वप्रयोगाः कर्मणि प्रयोगाः न, तत्र सर्वप्रयोगाः कृत्प्रत्ययानां कर्मणि प्रयोगाः न, केचन सिलेक्टेड कृत्प्रत्ययाः सन्ति, तेषां प्रयोगः कर्मणि भवन्ति, कृत्यप्रत्ययानां प्रयोगः अपि कर्मणि भवति। तदहं दर्शयामि। एतदेव सूत्रमस्ति तत्र तयोरेव, एतदस्ति पश्यतु, तयोरेव कृत्यक्तखलर्थाः इति तत्र सूत्रमस्ति। तयोरेव कृत्यक्तखलर्थाः इति तयोः इत्युक्ते भावकर्मणोः इत्यर्थः। तयोः इत्युक्ते भावकर्मणोः इति तस्य अर्थः। कृत्यक्तखलर्थाः अर्थात् कृत्प्रत्ययेषु कृत्यप्रत्ययाः इति सन्ति। तत्र कृत्यप्रत्ययाः इत्युक्ते वयं जानीमः, तव्यतव्यानीयरः इत्यादि प्रत्ययाः यत् अस्ति, भिन्नभिन्नप्रत्ययाः तत्र भवन्ति। तत्र कर्तव्यं करणीयम् इत्यादि रूपाणि यद् भवन्ति तत्सर्वं तत्र बहुविधप्रत्ययाः, 7-8 प्रकारप्रत्ययाः भवन्ति। ते कृत्यप्रत्ययाः इति भवति। कृदन्तप्रकरणस्य आदौ कृदन्तकृत्यप्रत्ययाः, तेषां प्रयोगः कर्मणि भवति। कारणं तत्र किमस्ति, जनरली कृत्प्रत्ययानां प्रयोगः कर्तरि भवति। एषः अपवादनियमः। कारण कर्तरि कृत् इति सूत्रमस्ति। कृत्प्रत्ययाः कर्तरि स्युः इति अस्ति। ये कृत्प्रत्ययाः भवन्ति तेषां प्रयोगः कर्तरि भवन्ति, कर्तृर्थे भवन्ति। तस्य अपवादनियमः अस्ति एषः, किं, कृत्यप्रत्ययानां प्रयोगः कर्मणि भवति। द्वितीयः, कृतप्रत्ययस्य प्रयोगः कर्मणि भवति। खल् इति एकः प्रत्ययः अस्ति। खल् इति प्रत्ययः अस्ति। खल् प्रत्ययस्य खलर्थाः प्रत्ययाः, खल् प्रत्ययः एवं तस्य अग्रे खल् प्रत्ययस्य अर्थः इव अर्थः येषाम् अन्येषां प्रत्ययानां भवन्ति, तेषामपि प्रयोगे। एतद् वस्तुतः उत्तरकृदन्तप्रकरणे अस्ति। यदा क्तप्रत्ययः, कृत्यप्रत्ययः इत्यादि विषयेषु भवताम् इतोपि जिज्ञासा अस्ति, एतत् कृदन्तकृत्यप्रकरणस्य अनन्तरं पूर्वकृदन्तप्रकरणस्य च पूर्णरूपेण मम वर्गः तत् वित् सेल्फ एक्सप्लेनेटरी नोट्स् अपि भवन्ति। यूट्यूब मध्ये भवन्तः मम तत्र द्रष्टुं शक्नुवन्ति। यदा कदाचित् कोऽपि तत्र मम अहमपि स्मरन् भवति, एकवारं शेर् करोतु तस्य लिङ्क् गणे, तर्हि भवन्तः एतत् द्रष्टुं शक्नुवन्ति। तत्र पूर्ण एक्स्प्लनेटरी नोट्स् सह तत् मया पूर्वकृदन्तप्रकरणपर्यन्तं तत्र कृतमस्ति। उत्तरकृदन्तस्य वर्गः एतत् कारकप्रकरणवर्गानन्तरं पुनः तद् भविष्यति। तत्र एतस्य स्पष्टता भवति। कारणम् अत्र विवरणं कर्तुं पूर्णतः न शक्यते, सामान्यविवरणम् एवमस्ति। कृत्यप्रत्ययाः, अनन्तरं क्तप्रत्ययः, अनन्तरं खलर्थाः प्रत्ययाः, एतेषां प्रयोगः भावार्थे अनन्तरं कर्मार्थे च भवतः इति तत्र एतस्य अर्थः। तर्हि तयोरेव भावकर्मणोः कृत्यसंज्ञकाः तखलर्थाश्च प्रत्ययाः भवन्ति इति तत्र उक्तं। तत्र एतत् कानिचन उदाहरणानि अपि तत्र ईषत्करः इत्यादिकं खलर्थस्य उदाहरणानि, शयितं भवता, असितं भवता इत्यादि उदाहरणानि अत्र दत्तानि सन्ति। अत्रत्य उदाहरणानि इदानीम् अस्माकम् आवश्यकता नास्ति। तत् वयं तत्र उदाहरणानि सन्ति, तत् पश्यामः। परन्तु केवलम् एवमेवं प्रयोगः भवति इति तत्र यदा यदा तत्र यदा कृत्यप्रत्ययस्य कर्तव्यः कटो भवता इत्यादि प्रयोगः तत्र भवति। एवं तर्हि कृत्यप्रत्ययाः, तप्रत्ययः, कलर्थप्रत्ययाः, एतेषां प्रयोगः भावार्थे अनन्तरं कर्मार्थे भवति इति इतः अवगन्तव्यं। तर्हि वयं पुनः तत्र पृष्ठतः एव गच्छामः, अस्माकं विषयं प्रति पुनरागच्छामः।
तर्हि अत्र पश्यतु कृत् इत्यस्य उदाहरणमस्ति अत्र दत्तमस्ति लक्ष्म्या सेवितः इति अस्ति। लक्ष्म्या सेवितः इति प्रयोगः अस्ति। लक्ष्म्या सेवितः कः इति प्रश्नः। तर्हि अत्रापि एवमेव अस्ति, तस्यापि उत्तरम् एतदेव अस्ति। तत्र लक्ष्म्या हरिः सेवितः इति अस्ति। तत्र पश्यतु एतदेव वाक्यमस्ति। तत्र लक्ष्म्या सेवितः इति वाक्यं। लक्ष्म्या सेवितः इत्युक्ते सेवितः इति कीदृशप्रत्ययान्तशब्दः भवति? तत्र तत्र अस्ति तप्रत्ययान्तः शब्दः भवति। तप्रत्ययान्तः शब्दः भवति, रैट्। तर्हि अयं सेवितः इति शब्दः अस्ति। सेवितः इति त इति प्रत्ययान्तः शब्दः। तदेव वयम् इदानीं दृष्टवन्तः। तप्रत्ययः कृत्यप्रत्ययः, तप्रत्ययः कलर्थप्रत्ययः कर्मणि प्रयुज्यते अथवा भावार्थे प्रयुज्यते। अत्र कर्मणि प्रयोगः। तर्हि सेवितः इति तप्रत्ययः। पश्यतु तप्रत्ययेन किम् अभिहितमस्ति? तप्रत्ययेन कर्म अभिहितमस्ति। तप्रत्ययेन कर्म अत्र अभिहितमस्ति। कर्ता अस्ति लक्ष्मी। तर्हि सेवितः इत्यनेन तत्र कस्य अभिधानं भवति? कर्मणः अभिधानं भवति। सेवितः इत्यत्र कर्मणः अभिधानं भवति। कर्मणः अभिधानं भवति। हरिः लक्ष्म्या हरिः सेवितः इति तप्रत्ययान्तः शब्दः। तत्र कर्म अभिहितं भवति। कर्मणः अभिधानमस्ति इति कृत्वा पुनः प्रातिपदिकार्थमात्रे इति तत्र प्रथमा विभक्ति हरिशब्दात्। वस्तुतः किमस्ति? कर्म हरि अस्ति। हरि अस्ति। लक्ष्म्या हरिः सेवितः इति। एतस्यैव वयं कर्तरिप्रयोगं कुर्मः तर्हि किं भवति? किं भवति? लक्ष्मीः हरिं किं करोति? सेवितवती इति भवति। तत्र क्तवतु प्रत्ययः भवति। सेवितवती इति भवति। सेवितवती इति भवति। एवं प्रयोगः भवति। तर्हि अत्र तु तप्रत्ययेन अत्र कर्तरि कृत् इति नियमः। तवतु प्रत्ययस्य प्रयोगः कर्तर्थे भवति। कर्तर्थे भवति इति कृत्वा अत्र लक्ष्मीः इति अस्ति। लक्ष्म्या इति तृतीया पुनः अत्र नास्ति। किमर्थम्? अत्र सेवितवती इति तवतु प्रत्ययेन कर्ता अभिहितः, कर्म अनभिहितं। तस्मात् अनभिहिते कर्मणि अत्र द्वितीया, कर्मणि द्वितीया इति द्वितीया भवति इति तप्रत्ययस्य अनन्तरं तवतु प्रत्ययस्य प्रयोगे एवं वैशिष्ट्यमस्ति। एतद् भवता सम्यक् द्रष्टव्यमस्ति, अन्यथा बहूनाम् अत्र स्खलनं भवति यदा प्रयोगे। तर्हि एवं प्राथमिकविषयः एषः। एवं बहु बहु उपरितनविषयः इति तथा किमपि नास्ति। तर्हि अत्र लक्ष्म्या हरिः सेवितः इति भवति। लक्ष्मीः हरिं सेवितवती इति भवति। तत्र एवं तस्य प्रयोगः भवति इति कृत्प्रत्ययेन कथं तस्य अभिधानं भवति इत्यस्य एतत् उदाहरणमस्ति एकम्। अन्य उदाहरणानि एवमेवं द्रष्टव्यानि भवन्ति यदा भिन्न भिन्न उदाहरणानि भवन्ति प्रयोगेण तदवगन्तुं शक्यते। अपरः विषयः अस्ति, तृतीयः विषयः। तर्हि तिङ् प्रत्ययेन कर्मणः अभिधानं भवति, कृत् प्रत्ययेन कर्मणः अभिधानं भवति, तद्धित प्रत्ययेनापि कर्मणः अभिधानं भवति। शतेन क्रीतः शत्यः इति तत्र एक तद्धित प्रयोगः अस्ति। शतेन क्रीतः शत्यः इति तत्र शत्यः इति प्रयोगः अस्ति। शतेन क्रीतः शत्यः इति अस्ति। तथा कथमस्ति इत्युक्ते शतशब्दात् यत् प्रत्ययान्तः शब्दः एषः। कस्मिन् अर्थे? शतशब्द तत्र एवमस्ति, किमस्ति? शत, आम्, तेन क्रीतम् इति। तत्र शत अनन्तरं किं भवति? यत् प्रत्ययान्तः शब्दः तत्र किम् अस्ति? शत्यम् इति अस्ति। शत्यं, शत्यः इति अत्र प्रयोगः।
शक्त्यः इति अस्ति अत्र। अत्र किमस्ति, यत् प्रत्ययः अस्ति तत्र तेन क्रीतम् इति सूत्रेण तत्र यत् प्रत्ययः भवति। तत्र यत् प्रत्यय विधायकं सूत्रमस्ति, तद्धितप्रकरणे अस्ति तेन क्रीतम् इति। तत्र तेन क्रीतम् इत्यर्थे यत् प्रत्ययः अत्र यः अस्ति सः प्रत्ययः कर्मणः अभिधानं करोति। तत्र शक्त्यः शतेन क्रीतः इति अस्ति। शतेन क्रीतः इति, शतेन क्रीतः इत्यत्र तस्य आशयः एवमस्ति, शतरूप्यकाणि दत्वा क्रीतः, क्रीतमित्यर्थे तस्य प्रयोगः शक्त्यं शक्त्यः तत् विशेषणमस्ति। तेन कारणेन यदा पुल्लिङ्ग स्त्रीलिङ्ग नपुंसकलिङ्गानुसारं तत्र शक्त्यः वा भवतु शक्त्यः वा भवतु सत्यं वा भवतु। तर्हि अस्मिन् उदाहरणे एवमस्ति, तत्र यत् प्रत्ययः अस्ति तत्र यत् प्रत्ययः कर्मबोधकः अस्ति। कर्मबोध वस्तुतः शतेन क्रीतम् इति तत्र कर्मविषयः अस्ति खलु। शतेन क्रीतं किमपि, तर्हि कर्मणः बोधनं तत्र शतेन क्रीतम् इति, क्रीतम् इति तप्रत्ययान्तः शब्दः। शतेन क्रीतम् इत्यर्थे तप्रत्ययान्तार्थे कः प्रत्ययः आगतः, यत् प्रत्ययः आगतः। क्रीतं शतेन क्रीतं, क्रीतम् इति शब्दः कीदृशान्तः, तप्रत्ययान्तः शब्दः। तस्मिन् अर्थे कः प्रत्ययः अत्र प्रयुक्तः, यत् प्रत्ययः प्रयुक्तः। यत् प्रत्ययः प्रयुक्तः इत्युक्ते सः यत् प्रत्ययः कर्मबोधकं भवति, कर्मकारकं बोधयति। कर्मकारकं बोधयति इति कृत्वा तत्र यत् प्रत्ययेन कर्मकारकम् उक्तं, तस्मात् पुनः तत्र द्वितीया विभक्ति नास्ति। तत्र पुनः किं भवति, तत्र शक्त्यः इत्येव प्रयोगः भवति। कारणं तस्य कर्मबोधकत्वं तत्र अन्तर्भवति, तस्मिन्नेव अन्तर्भवति। तस्मात् पुनः किं नास्ति, शक्त्यः इत्यत्र पुनः द्वितीया नास्ति, अन्य केवल किमस्ति तत्र प्रथमा विभक्ति अस्ति। अन्यथा शतेन क्रीतं, क्रीतम् इति अस्ति खलु, तर्हि तस्मिन् क्रीतमिति तत्र यत्किमपि क्रयणं करोति तत् कर्म अस्ति। तर्हि तस्मिन् अर्थे वस्तुतः द्वितीया विभक्ति भवितुमर्हति, परन्तु तथा नास्ति। तत्र यत् प्रत्ययः कर्मणि प्रयुक्तः, तेन क्रीतम् इति कर्मणि अर्थे प्रयुक्तः, तस्मात् पुनः तत्र द्वितीया विभक्ति नास्ति। तस्मात् प्रथमा विभक्ति शक्त्यः इति प्रयोगः। तस्य अर्थः अस्ति शतेन क्रीतं। शतेन क्रीतम् इत्यर्थे तत्र शतेन क्रीतः इत्यर्थे तत्र शक्त्यः इति, शतरूप्यकाणि दत्वा यत्किमपि वस्तु विशेषं क्रीणाति शक्त्यः इत्युच्यते। तत्र तद्धितप्रकरणे एतस्य विवरणम् अधिकं भवन्तः प्राप्तुं शक्नुवन्ति। तर्हि सामान्यतः एवमस्ति, तद्धितप्रत्ययेनापि कर्मणः अभिधानं भवति इत्यस्य कृते आचार्यः इदमेकम् उदाहरणं तत्र दर्शितवान्। तदेव तद्धितः शतेन क्रीतः शक्त्यः इति तस्य उदाहरणं। तद्धितप्रत्ययः अस्ति अत्र यत् प्रत्ययः अत्र अस्ति। यत् प्रत्ययः अस्ति इति तत्र एतदेव अत्र अस्ति, दत्तम् अस्ति। शतेन क्रीतः शक्त्यः पटः इति, शक्त्यः पटः इति तत्र वाक्यशेषमपि वयं कुर्मः। किमपि चित्रं स्वीकृतं केनापि, पटः अथवा वस्त्रविशेषं स्वीकृतं केनापि, तर्हि शतेन क्रीतः इत्यर्थे शक्त्यः पटादिः यत्किमपि वस्तुविशेषः, शक्त्यः पटः इत्युक्ते शतेन क्रीतः पटः इत्यर्थे शक्त्यः पटः। तर्हि क्रयणस्य वस्तु ईप्सिततममस्ति, क्रयणमस्ति। शक्त्यः इत्यत्र शक्त्यः पटः, तत्र शक्त्यः किमस्ति, ईप्सिततमम् अस्ति। ईप्सिततमम् अस्ति चेत् तत्र द्वितीया भवितुमर्हति, परन्तु न भवति कर्मसंज्ञा। तत्र कर्मसंज्ञा अस्ति, परन्तु तस्य बोधनं केन प्रत्ययेन भवति, यत् प्रत्ययेन भवति इति कृत्वा तत्र शक्त्यः पटः इति प्रयोगः। तत्र द्वितीया विभक्ति नास्ति। तत्र अस्ति शताचठन्यतावशते इति यत् प्रत्ययः तद्धितः इति। तत्र अत्र कर्मणः
तद्धितेन उक्तत्वात् न द्वितीया इति। अत्र अत्र कर्मकारकम् अथवा कर्मसंज्ञा कर्मकारकं तद्धितेन उक्तत्वात्। तद्धितेन उक्तत्वात् इत्युक्ते तद्धितप्रत्ययेन उक्तत्वात् इत्यर्थः। यदा पूर्वं वयं कृत् प्रत्ययेन उक्तत्वात् इति दृष्टवन्तः, तदनन्तरं तिङ् प्रत्ययेन उक्तत्वात् इत्यपि दृष्टवन्तः। अत्र तद्धितप्रत्ययेन उक्तत्वात् न द्वितीया इति, तत्र प्रथमा एव भवति इति अस्ति। तर्हि तिङ् कृत् तद्धित इति विषयत्रयं कृत् प्रत्ययेन कर्मणः अभिधानम्, अनन्तरं तिङ् प्रत्ययेन कर्मणः अभिधानं, तदनन्तरं पुनः एतेन केन तद्धित प्रत्ययेन कर्मणः अभिधानम् इति त्रयम् अस्माभिः इदानीं दृष्टं। तत्र पुनः अस्ति समासः इति। तत्रापि एवमस्ति, समासैः इति। अयमपि अविभक्तिकनिर्देशः तत् उदाहरणसूचनाय इति। अत्रापि तत्र समास इत्येव उक्तं, विभक्ति तत्र दत्तमस्ति कृत् तद्धित समासैः इति। तत्र एकम् उदाहरणमस्ति, प्राप्तानन्तः इति शब्दः। प्राप्तानन्तः इति शब्दः, प्राप्तानन्तः देवदत्तः इति पूर्णं वाक्यं। प्राप्तानन्तः देवदत्तः इति पूर्णं वाक्यं स्वीकरोतु। तत् प्राप्तानन्तः इत्यस्य किं भवति, तस्य समासः कथं भवति इत्युक्ते प्राप्तः आनन्तः यं सः इति प्राप्तानन्तः। तस्य विग्रहवाक्ये एव तस्य रहस्यमस्ति। किमस्ति? प्राप्तः आनन्दः यम् इति अस्ति। यम् इति प्राप्तः आनन्दः यम् इति अस्ति। यं सः इति अस्ति तस्य विग्रहवाक्यं। प्राप्तः आनन्दः यं सः इति प्राप्तानन्तः इति बहुव्रीहिसमासः। इति बहुव्रीहिसमासः प्राप्तानन्तः इति। तर्हि अत्र पश्यतु, प्राप्तः आनन्दः अर्थात् यस्मै आनन्दः प्राप्तः इत्यर्थे तत्र बहुव्रीहिसमासः अस्ति। अनेकम् अन्यपदार्थे इति तत्र सूत्रम्। अनेकम् अन्यपदार्थे इति तत्र सूत्रेण द्वितीया विभक्त्यर्थे तत्र अयं समासः अस्ति। वयं जानीमः द्वितीयार्थक बहुव्रीहि अस्ति। अयं द्वितीयार्थक बहुव्रीहि अस्ति। द्वितीयार्थक बहुव्रीहि अस्ति इति कृत्वा तत्र यम् इति तत्र समासे यम् इत्यनेन तत्र कर्मणः बोधनं तत्र जातमस्ति। यम् इत्यनेन कर्मबोधकमस्ति। तेन कर्मकारकं बोधयति। कर्मकारकं बोधयति इति कृत्वा पुनः प्राप्तानन्दम् इति आनन्दः अस्ति खलु। तत्र प्राप्तम् ईप्सिततमं किमस्ति? देवदत्तस्य ईप्सिततमम् अस्ति आनन्दः। तर्हि तत्र कर्मसंज्ञा अस्ति, ईप्सिततमस्य कर्मसंज्ञा अस्ति। परन्तु तत् कर्मसंज्ञा कर्मकारकं तत्र यम् इत्यनेन तत्र बोधयति समासे। बहुव्रीहिसमासे द्वितीयार्थक बहुव्रीहि अस्ति इति कृत्वा भवन्तः जानन्ति बहुव्रीहिसमासं यदा बहुव्रीहिसमासे तत्र द्वितीयार्थक बहुव्रीहिः अपि भवति, तत्र तृतीयार्थक बहुव्रीहिरपि भवति, चतुर्थ्यर्थक बहुव्रीहिरपि भवति, भिन्नभिन्नप्रकारः अस्ति। तत्र यं सः इति यद् दृश्यते तत्तु द्वितीयार्थक बहुव्रीहिः अस्ति। तर्हि तत्र द्वितीयायाः अर्थः कर्म इति अस्ति। तत् कर्म अत्र यम् इत्यनेन बोधितम् अस्ति। तेन कारणेन पुनः आनन्दः इति तत्र द्वितीया विभक्तेः आवश्यकता नास्ति। किमर्थं? यम् इत्यनेन कर्म अभिहितमस्ति। तत् कथम् इति भवन्तः एकवारमपि चिन्तयन्तु। तत्र अयं समासः बहुव्रीहिसमासः। कीदृश बहुव्रीहिसमासः? द्वितीयार्थक बहुव्रीहिसमासः। द्वितीयार्थेन अत्र द्वितीयार्थः नाम द्वितीयायाः अर्थः नाम कर्म अस्ति। द्वितीयार्थः नाम कर्म। तर्हि कर्म अत्र यम् इत्यनेन अत्र अभिहितमस्ति। तेन कारणेन तत्र ईप्सिततममस्ति आनन्दः, परन्तु तस्य किं नास्ति? पुनः तत्र द्वितीया विभक्ति नास्ति। तस्मात् तत्र कीदृशं रूपं भवति? तत्र
प्राप्तानन्दः प्राप्तानन्दः इति भवति। प्राप्तानन्दः इति वयम् एवं तस्य एवं एकं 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 कर्तृपदमपि योजयामः। प्राप्तानन्दः देवदत्तः इति अस्ति। प्राप्तानन्दः देवदत्तः इति एकम् एक पूर्णवाक्यार्थं प्राप्तानन्दः इत्येव तत्र अस्ति, परन्तु प्राप्तानन्दः देवदत्तः इति भवति, तत्र प्रयोगः भवति। इदानीं भवन्तः एतत् ज्ञातवन्तः इति तर्हि प्रायेण कृत् तद्धित समास प्रायेण तिङ् उदाहरणमुक्तं, तत्र वयं हरिः सेवितः इति उदाहरणमुक्तं। तदनन्तरं तत्र द्वितीयं हरिः सेव्यते इति उक्तं। तिङ् इति कृत् इत्यस्य लक्ष्म्या सेवितः इति उदाहरणम् अस्माभिः दृष्टं। तदनन्तरं तद्धितस्य वयम् उदाहरणं दृष्टवन्तः। शतेन क्रीतः शत्यः इति उदाहरणं वयं दृष्टवन्तः। तदनन्तरं पुनः अग्रे प्राप्तानन्दः इति तत् एतस्य कृते उदाहरणं। तद्धितस्य तद्धितद्वारापि किं भवितुमर्हति, समासद्वारापि तत्र किं भवितुमर्हति, समासद्वारापि कर्मणः अभिधानं भवितुमर्हति। एवं चतुष्प्रकारेण कर्मणः अभिधानं भवति। एतेषु येन केनापि प्रकारेण अभिधानं यत्र नास्ति तत्र अनभिहिते इति तत्र कर्मणि अनुक्ते कर्मणि द्वितीया स्यात्। अन्यत्र कर्म बोधनाय द्वितीया विभक्तेः आवश्यकता नास्ति। अर्थात् एतेषु सन्दर्भेषु कर्मणः यदि अभिधानं भवति चेत् इति तस्य एतावत् विवरणमस्ति। इदानीं पुनः वयम् अत्र टेक्स्ट् पश्यामः। पश्यतु, इतः आरब्धः विषयः अभिधानं च प्रायेण तिङ् कृत् तद्धित समासैः। तिङ् हरिः सेव्यते, कृत् लक्ष्म्या सेवितः, तद्धितः शतेन क्रीतः शत्यः। समासः प्राप्तः आनन्दः यं सः प्राप्तानन्दः इति तावत्पर्यन्तम् उक्त्वा इतोपि एकः प्रकारः इतोपि अस्ति। क्वचित् निपातेन अपि कर्मणः अभिधानं भवति। क्वचित् निपातेन अपि अभिधानं भवति इति तत्र इतोपि एकम् उदाहरणम् एकः प्रकारः तत्र उक्तः अस्ति। तदस्ति किं वाक्यमस्ति, कालिदासस्य एकः श्लोकः तत्र दत्तः अस्ति। विषवृक्षोऽपि संवर्ध्य स्वयं छेतुम् असाम्प्रतम् इति एकं वाक्यं तत्र तस्य उदाहरणाय तत्र दत्तमस्ति। तत्र एवमस्ति, विषवृक्षः अपि संवर्ध्य, यदि कश्चन विषवृक्षः तस्य किं भवति, यदि तत् स्वयं तस्य वर्धनं कृत्वा तदनन्तरं तस्य कर्तनम् इति स्वयं करणीयम् इति न युज्यते इति तस्य वाक्यस्य आशयः। अर्थात् कोऽपि वा भवतु, जलादिकं स्थापयित्वा वृक्षः वर्धितः, तदा ज्ञातं विषवृक्षः अस्ति एषः। तर्हि एतदेक उपमारूपेण तत्र कुत्रचित् तारकासुरविषये वा कस्यचित् विषये तत्र उक्तमस्ति कालिदासः। वृषवृक्षोऽपि किं भवति, संवर्ध्य संवर्धनं कृत्वा स्वयं छेतुं, स्वयं तस्य कर्तनं कर्तुं न युज्यते इति तस्य आशयः। अत्र एवमस्ति, असाम्प्रतम् इति शब्दः अस्ति। अत्र असाम्प्रतम् इति निपातः अस्ति। तत्र असाम्प्रतम् इति शब्दः तत्र निपातितः शब्दः अस्ति। असाम्प्रतम् इति निपातनमस्ति। कस्मिन् अर्थे निपातितमस्ति तद् अवगन्तव्यं। तदा एव तस्य साम्प्रतम् इत्युक्ते युज् धातोः युज्यते इति अस्ति। साम्प्रतम् इत्युक्ते तस्य आशयः एवमस्ति, उचितं नास्ति इत्यर्थः। तत्र उचितं नास्ति इत्यर्थे असाम्प्रतम् इति शब्दः निपातितः शब्दः। अस्मिन् प्रयोगे एवमस्ति, नै समासः अस्ति, न साम्प्रतम् इति असाम्प्रतम् इति प्रयोगः अस्ति। तत्र एवमस्ति, भवन्तः तत्र द्रष्टुं शक्नुवन्ति, तत्र दत्तमस्ति साम्प्रतमित्यस्य हि
युज्यते इत्यर्थः। युज्यते इत्यर्थः उचितम् इत्यर्थे औचित्यं दर्शयति। युज्यते इति युज् धातोः निष्पन्नः शब्दः। तत्र युज् धातु दिवादिगणे अस्ति, तस्मात् लट् लकारे इति भवति कर्तरि। तत्र लट् लकारः, तदा तत्र युज्यते इति तत्र कर्मणि तस्य प्रयोगः। तत्र युज्यते इति तत्र किं भवति, युज्यते इति तत्र प्रयोगः, अर्थः तस्य साम्प्रतम् इत्यस्य युज्यते इति अर्थः, न युज्यते इत्यर्थे असाम्प्रतम् इति तत्र प्रयोगः। तत्र एवमस्ति, असाम्प्रतम् इति शब्दः निपातः। तेन किं भवति, सः निपातः कं बोधयति, अत्र कर्माणं बोधयति, कर्मकारकं बोधयति। वस्तुतः अत्र चेतनस्य ईप्सिततमः वृक्षः अस्ति। अस्मिन् वाक्ये ईप्सिततमः किमस्ति, विषवृक्षः, राइट। कारण क्रिया चेतनक्रियायाः कृते, चेतनक्रियायां तत्र इष्टतमः अस्ति तत्र विषवृक्षः ईप्सिततमः। ईप्सिततमः विषवृक्षः अस्ति चेत् तस्मात् वस्तुतः किं भवितुम् अर्हति, द्वितीया विभक्ति भवितुम् अर्हति कर्मकारकमिति कृत्वा। परन्तु तस्मिन् अर्थे कर्मार्थे तत्र असाम्प्रतम् इति अथवा न युज्यते, असाम्प्रतम् इति निपातः अत्र प्रयुक्तः। तेन निपातेन वस्तुतः तत्र कर्मकारकम् अत्र उक्तमस्ति, कर्मकारकम् अभिहितमस्ति। कर्मकारकस्य अभिधानम् अस्ति इति कृत्वा पुनः विषवृक्षः इति शब्दात् द्वितीया विभक्ति न भवति, अन्यथा द्वितीया विभक्ति तत्र भवितुम् अर्हति स्म। कारणं तत्र ईप्सिततमत्वम् अस्ति विषवृक्षस्य, कारण कर्तनस्य ईप्सिततम कर्तनक्रियया सम्बद्धुम् इष्टतमम् अस्ति विषवृक्षः। तस्मात् विषवृक्षस्य कर्मसंज्ञा अस्ति, कर्मसंज्ञा अस्ति इति कृत्वा कर्मणि द्वितीया इति सूत्रेण तत्र द्वितीया भवितुम् अर्हति। परन्तु इदानीम् अत्र न भवति। किमर्थम् इत्युक्ते तत्र कर्मकारकम् असाम्प्रतम् इति निपातेन तस्य आशयः अर्थः न युज्यते, न युज्यते इत्यर्थः। न युज्यते इत्यर्थः तस्मिन् अर्थे यत् निपातमस्ति तेन निपातेन अत्र कर्मणः अभिधानं भवति, कर्मणः अभिधानं भवति निपातेन इति कृत्वा पुनः तत्र वृक्षवृक्षोऽपि इति तस्मात् किं न भवति, तस्मात् एतत् अर्थात् पुनः कर्मणि द्वितीया इति द्वितीया विभक्ति न भवति, प्रातिपदिकार्थ मात्रे इति तत्र प्रथमा भवति। तस्मात् विषवृक्षोऽपि संवर्ध्य स्वयं छेतुम् असाम्प्रतम् इति वाक्ये असाम्प्रतम् इति निपातेन कर्मणः अभिधानं भवति, कर्मणः अभिधानात् पुनः तत्र द्वितीया नास्ति, विषवृक्षः इति प्रथमा भवति इति एतावत् तस्य विवरणमस्ति इति एतेन उदाहरणेन सह कर्मणि द्वितीया इति सूत्रस्य विवरणम् अत्र सम्पूर्णं भवति। एतत् पश्यतु, एतावत् अस्ति कर्मणि द्वितीया। एतत् सूत्रं बहु सारगर्भं सूत्रमस्ति, बहु विवरणात्मकं सूत्रम्। अनुक्ते कर्मणि द्वितीया एवं दृश्यते चत्वारि वाक्यानि, परन्तु वस्तुतः बहु विवरणमस्ति अत्र। एतस्य अधिकतया ध्यानेन एतत् पठनीयं। तत्र कर्तरिप्रयोगस्य कर्मणि प्रयोगस्य रहस्यं वस्तुतः अस्मिन् सूत्रे अस्ति। अनुक्ते कर्मणि द्वितीया स्यात्, हरिं भजति, अभिहिते तु कर्मणि प्रातिपदिकार्थमात्रे इति प्रथमा एव, अभिधानं च प्रायेण तिङ्कृत्तद्धितसमासैः इति हरिः सेव्यते, कृतलक्ष्म्या सेव्यतः, तद्धितः शतेन क्रीतः शत्यः इति। तदनन्तरम् एतत् समासः प्राप्तः आनन्तः यं सः प्राप्तानन्तः, क्वचित् निपातेनाभिधानं तत्र यथा वृषवृक्षोऽपि संवर्ध्य स्वयं छेतुम् असाम्प्रतम् इति साम्प्रतमित्यस्य हि युज्यते इत्यर्थः इति एतावत् इदानीम् एतस्य विवरणम्। इदानीं वयम् अग्रिमसूत्रं प्रति गच्छामः। इदानीं यदि ईप्सिततमम् इति यदुच्यते,
ईप्सिततमस्य कर्मकारकत्वम् अस्ति इति, परन्तु कदाचित् काचित् क्रिया ईप्सितं नास्ति, अनीप्सितमस्ति, बलेन करणीयम् आपतति, ईप्सिततमं नास्ति। तर्हि तस्य प्रयोगे कथं भवति इति प्रश्नः अस्ति। अर्थात् ईप्सिततमं कुत्रचित् न्यूट्रल् भवति, एवं एवं महती इच्छा इति किमपि नास्ति, सामान्यमस्ति। तादृशसन्दर्भेषु कथं भवति इति विषयः अपि अत्र चर्चितः अस्ति महर्षिणा पाणिनिना। तस्मिन् विषये अहं किञ्चित् एतत् दर्शयामि, पश्यतु। अत्र भवतां पुरतः एक स्लैड् अस्ति, अत्र पश्यतु। एकम् उदाहरणं, तत्र उदाहरणद्वयं तत्र दत्तमस्ति। किं किं दत्तमस्ति इति भवन्तः पश्यन्तु। एकमस्ति, प्रथमम् उदाहरणमस्ति, पान्थः ग्रामं गच्छन् तृणं स्पृशति इति एकं वाक्यं। पान्थः ग्रामं गच्छन् तृणं स्पृशति इति एकं वाक्यं। द्वितीयं वाक्यमस्ति विषं भुङ्क्ते इति द्वितीयं वाक्यम्। इति अत्र वाक्यद्वयमस्ति। तत्र पश्यतु, अस्य नियमः अस्ति, यदा एकः ग्रामं गच्छति, ग्रामगमनकाले यदा पद्भ्यां गच्छति, ग्रामगमनकाले मार्गे तृणानि सन्ति, तृणस्पर्शः भवति। तृणस्पर्शः भवति चेत् तत्र कथं भवति? तत्र तृणस्पर्शः तु ईप्सिततमं नास्ति, ग्रामगमनम् ईप्सिततमम् अस्ति, ग्रामगमनम् ईप्सिततमम् अस्ति, परन्तु तृणस्पर्शः इति कुत्र ईप्सिततमः अस्ति? गमनकाले एवमेवम् अभवत्। तर्हि तत्र कः नियमः इति चेत् तदर्थं पाणिनिना इदं सूत्रम् उक्तमस्ति, तथा युक्तं च अनीप्सितम् इति तत्र सूत्रमस्ति। तथा युक्तं च अनीप्सितम् इति त्रिपदं सूत्रमस्ति। तत्र तस्य आशयः एवमस्ति, ईप्सिततमवत् क्रियया युक्तम् अनीप्सितमपि कारकं कर्मसप्ज्ञं स्यात् इति तस्य आशयः। किमस्ति? ईप्सिततमवत् क्रियया, अर्थात् तत्र ईप्सिततमवत् क्रिया अस्ति। ईप्सिततमवत् क्रियया इत्युक्ते तत्र क्रियाया युक्त ईप्सिततमस्य समानम् अनीप्सितं यत् तदुपेक्ष्यमस्ति। अत्र विषयद्वयमस्ति, एकम् अपेक्ष्यमस्ति, एकम् उपेक्ष्यमस्ति। किम् अपेक्ष्यमस्ति? ग्रामगमनम् अपेक्षा अस्ति, ईप्सिततमः अस्ति, परन्तु तेन सह युक्तः उपेक्ष्य अस्ति किं? तृणस्पर्शः। तदपेक्षा नास्ति। तत् एवं तृणस्पर्शं कृत्वैव अहं ग्रामं गच्छामि इति तस्य इच्छा नास्ति, तथा किमपि नास्ति। गमनकाले तदभवत्, तावदेव अस्ति। अर्थात् अहं पुनः तृणस्पर्शं विना तु न गच्छामि, तेनैव गच्छामि इति नियमः नास्ति, निर्बन्धः नास्ति, तत्र तत् भवति। परन्तु तत्र क्रिया विषयद्वयम्, एकं तु अपेक्षा, अपरं तु उपेक्षा। अपेक्षा नाम ग्रामगमनम् इति तत्र अपेक्षा, अपरं तु तत्र तृणस्पर्शः इति उपेक्षा। तर्हि यदा ईप्सिततम क्रिया अस्ति तत्र तेन युक्त, तत्र किं भवति? क्रिया युक्त ईप्सिततमेन समान, ईप्सिततमवत् इति अस्ति। वत् इति तेन तुल्यं क्रिया, तेन तुल्यं क्रिया चेत् वति इति वति प्रत्ययः। ईप्सिततमवत् इति, ईप्सिततमवत्, ईप्सिततम क्रिया तत्र अस्ति, तद्वत् अपरक्रिया तेन सह भवति, तर्हि युक्तम् अनीप्सितमस्ति। तत् ईप्सितं किमपि नास्ति, उपेक्षमस्ति, अनीप्सितमपि कारकं कर्मसप्ज्ञं स्यात् इति अस्ति। तत्र पश्यतु, ईप्सिततमं कर्म भवति इति पूर्वसूत्रेण उक्तं, कर्तुरीप्सिततमं कर्म, अनीप्सितमपि कर्म भवति। अत्र एतेन सूत्रेण अनीप्सितस्यापि कर्मसंज्ञा विधीयते, परन्तु तत्र नियमः अस्ति। कीदृशः नियमः? ईप्सिततमवत् क्रियया युक्तम् इति अस्ति। तत्र पश्यतु, तस्य विवरणं कथम् इति एकवारं पश्यामः। तदित्थं यदा अत्र अपरमेकम् उदाहरणं तत्र दत्तमस्ति किञ्चित्, भक्तः गङ्गां स्पृशति इति उदाहरणं। तत्र स्पर्शनक्रिया तत्र अस्ति। सा स्पर्शनक्रिया कीदृशी अस्ति? भक्तस्य स्पर्शनक्रियाजन्यसंयोगः गङ्गायां भवति। गङ्गायां भवति इति कृत्वा तत्र किमस्ति? भक्तस्य तत्र
एवमस्ति भक्तस्य स्पर्शनक्रिया अस्ति, भक्तस्य स्पर्शनक्रियाजन्य संयोगः गंगायां भवति। तथैव किं भवति, पान्थः ग्रामं गच्छन् तृणं स्पृशति इत्यादौ अपि पान्थस्य स्पर्शनक्रियाजन्य संयोगः तृणे भवति। राइट, स्पर्शः समानः, एकीदृशः फिजिकली भौतिकदृष्ट्या स्पर्शः समानः। भक्तः गंगां स्पृशति इत्यत्र स्पर्शनक्रिया अस्ति। पान्थः ग्रामं गच्छन् तृणं स्पृशति इत्यत्रापि स्पर्शनक्रिया अस्ति, उभयत्रापि स्पर्शनक्रिया अस्ति। कः भेदः अस्ति द्वयोः मध्ये इत्युक्ते पूर्वत्र इत्युक्ते प्रथमवाक्ये भक्तः गंगां स्पृशति इति, तत्र प्रथमवाक्ये भक्तस्य इच्छा अस्ति। कुत्र भक्तस्य इच्छा अस्ति, तत्र गंगास्पर्शने, गंगास्पर्शने भक्तस्य इच्छा अस्ति। तस्मात् किं भवति, गंगा अत्र ईप्सिततमा, तस्मात् गंगा अत्र ईप्सिततमा इति अस्ति प्रथम उदाहरणे। तस्मात् किं भवति, ईप्सिततमा अस्ति इति कृत्वा कर्तुरीप्सिततमं कर्म इति सूत्रेण तत्र कर्मसंज्ञा भवति। कारणं गंगा ईप्सिततमा अस्ति, बुद्ध्या तत्र स्पर्शार्थमेव गतवान्, अपेक्षा अस्ति। परन्तु द्वितीये उदाहरणे तृणं स्पृशति इत्यत्र तु पान्थस्य अहं तृणं स्पृशामि इति इच्छा नास्ति। द्वितीये वाक्ये अहं तृणं स्पृशामि इति इच्छा नास्ति। परन्तु किमस्ति, तथापि किं भवति, क्रियाजन्य संयोग रूप फलाश्रयः अस्ति, सः अपि तृणः क्रिया अस्ति खलु। स्पर्शन क्रियया किं भवति, कस्य स्पर्शनं भवति, तृणस्य स्पर्शनं भवति। तर्हि तत्र किं भवति, क्रियाजन्य किं भवति, संयोगरूप, क्रियाजन्य संयोगरूप फलाश्रयत्वात् तृणं कर्मसंज्ञां प्राप्नोति। केन सूत्रेण, एतेन सूत्रेण, तथा युक्तं च अनीप्सितमिति। उभयत्रापि स्पर्शनक्रिया अस्ति, परन्तु एकत्र स्पर्शनक्रियायाः तत्र इच्छया भवति, अपरत्र स्पर्शनक्रिया अनिच्छया भवति इति अस्ति। तस्मात् प्रथमवाक्ये अपेक्षाभावः अस्ति, द्वितीयवाक्ये उपेक्षाभावः अस्ति इति तयोर्मध्ये भेदः। तर्हि ईप्सिततमवत् सर्वम् अत्र भवति। यदा गंगां स्पृशति इत्यत्र यः व्यापारः भवति, ते सर्वे व्यापारः, सः व्यापारः तु अत्रापि भवति, सः व्यापारः तु अत्रापि भवति। तर्हि ईप्सिततमवत् यदा गंगां स्पृशति इत्यत्र ईप्सिततमत्वमस्ति, तद्वत् सर्वं किं भवति, क्रियाजन्य तद्वयं जानीमः किमस्ति, क्रियाजन्य संयोगरूप फलाश्रयत्वं यथा गंगायाम् अस्ति, तद्वत् तृणे अपि अस्ति। राइट, क्रियाजन्य संयोगरूप फलाश्रयत्वं कस्मिन् अस्ति, तृणे अपि अस्ति। यदा तत्र क्रियाजन्य संयोगरूप फलाश्रयत्वं गंगायाम् अस्ति, तद्वत् अत्र तृणेपि अस्ति। भेदः कुत्र अस्ति, प्रथमम् इच्छया भवति, द्वितीयम् इच्छां विना इति अर्थः, द्वितीयम् इच्छां विना इत्यर्थः। तर्हि पान्थः ग्रामं गच्छन् तृणं स्पृशति इत्यत्र ग्रामः ईप्सिततमः एव इति कर्तुर् ईप्सिततमं कर्म इति सूत्रेणैव तत्र कर्मसंज्ञां प्राप्नोति। तत्र पुनः तृणस्य किमस्ति, ततः द्वितीय इति उक्तं। तृणस्य किमस्ति, तृणस्य उदासीनत्वेपि तद् उदासीनमस्ति। तृणः किमस्ति, ईप्सिततमः एव कर्तुरीप्सितं कर्मसंज्ञां प्राप्नोति। तृणं तु उदासीनं, यतः तृणस्पर्शः गमनसमये नान्तरीयकतया भवति, अर्थात् तेन सह भवति। अर्थात् एतदेवं करणीयम् इति नास्ति, न तु पान्थस्य इच्छया। तथापि स्पर्शजन्यसंयोगः अस्ति इति अनेन सूत्रेण तृणं कर्मसंज्ञां प्राप्नोति। ततः कर्मणि द्वितीया इति तत्र द्वितीया विभक्ति भवति, तथा द्वितीया विभक्तिः भवति।
इदानीं विषं भुङ्क्ते इति एकम् उदाहरणम् इतोपि अस्ति, तद् वयम् अग्रिमवर्गे तस्य विवरणम् अहं करिष्यामि। तदनन्तरं वयं तथा युक्तं च अनीप्सितम् इति सूत्रस्य इतोपि एकवारं पुनः वयं तत्र अभ्यासं कुर्मः इति वयम् अत्र इदानीं तिष्ठामः। शान्तिमन्त्रेण लं कुर्मः। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित्